ॐ नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। परम पूज्यान् पदवाक्य प्रमाण पारावारिणान् श्री विश्वनाथ स्वरूपान् अस्मत् गुरुचरणान् साष्टांगं प्रणिपत्य अस्माकं सर्वेषां पूज्यान् स्वामी चरणान् साष्टांगं नमस्कृत्य अद्यतनं व्याख्यानं प्रारभ्यते। यह चतुर्दश सूत्राणां कस्मिन् सूत्रे अंतर्भावः इति भट्टनागेशैः लघुशब्देन्दुशेखरे प्रदर्शितं। तस्मिन्नेव क्रमे अद्य स्वौजस् इति सूत्रस्य स्वादिसंज्ञाविधायकत्वं स्वादिप्रत्ययविधायकत्वं च वर्तते इति इत्यतः अद्य विचारः प्रारभ्यते। तत्र सुपः इति सूत्रं वर्तते। सुपः इति सूत्रजन्य शाब्दबोधार्थं सुपपदार्थस्य ज्ञानम् अपेक्षितमस्ति। अत्र सुप् शब्देन सुप्रत्यहार एव विवक्षितः। प्रत्यहार संज्ञा विधायकं सूत्रं वर्तते आदिरन्तेन सहेता। अतः आदिरन्तेन सहेता इति सूत्रं प्रत्यहार संज्ञा विधानाय स्वौजस् इति सूत्रेण सह एकवाक्यतया संबध्यते। एकवाक्यतायां सत्यां स्वादिपान्त समुदाय घटक प्रत्ययस्य सुप् संज्ञा भवति इति सुप्पदस्य शक्तिग्रहः स्वौजस् इति सूत्रे एव जायते। तथा च आदिरन्तेन सहेता इति सूत्रस्य यदा स्वौजस् इति सूत्रे एकवाक्यता जाता तदा आदिरन्तेन सहेता इति सूत्रं स्वौजस् इति सूत्र सहाय्येनैव सुप्रत्यहार संज्ञा कृता। अतः स्वौजस् इति सूत्रस्य स्वादिसंज्ञा विधायकत्वं स्वातन्त्र्येण आदिरन्तेन सहेता इति सूत्रं
सुप संज्ञां नैव संपादयति अपितु स्वौजस इति सूत्र साहाय्येनैव सुप संज्ञां संपादयति। अतः स्वौजस इति सूत्रस्यापि सुप संज्ञा संपादकत्वं वर्तते, सुप संज्ञा विधायकत्वम् अस्ति। अतः अस्य संज्ञा सूत्रत्वम् अथ च ज्ञात प्रातिपदिकात् इति सूत्रं स्वौजस इति सूत्रे अधिक्रियते। तत्र ज्ञात ग्रहणस्य अन्य प्रयोजनकत्वेपि प्रातिपदिकाधिकारस्य स्वौजस इति सूत्रे सत्वात् प्रातिपदिकात् परः प्रत्यय संज्ञकः स्वादयः भवन्ति। अस्यार्थस्य बोधनात् स्वौजस इति सूत्रस्य स्वादि प्रत्यय विधायकत्वमपि अस्ति। एवंच अस्माभिः किम् अवगतम्? स्वौजस इति सूत्रं स्वतंत्रतया न विधिसूत्रं न वा संज्ञासूत्रम् अपितु संज्ञात्व समानाधिकरण विधिसूत्रत्वं स्वौजस इति सूत्रे वर्तते। संज्ञासूत्रत्वमपि अस्ति, विधिसूत्रत्वमपि अस्ति। एवंच संज्ञासूत्रत्व समानाधिकरण विधिसूत्रत्वं स्वौजस इति सूत्रे अस्ति। अतः इदं वक्तुं शक्यते यत् स्वादि संज्ञा विधान पुरस्सरं स्वादि प्रत्ययानां विधानं स्वौजस इति सूत्रेण क्रियते। तदुक्तं नागेश भट्टैः स्वौजस इत्यादीनामपि तदेक वाक्यतया सुवादि संज्ञा सूत्रत्वं स्वादि विधायकत्वं चेति बोध्यम्। स्वौजस इत्यादि सूत्राणामपि आदि शब्देन तिप्तश्चि इति सूत्रं ग्राह्यम्। तदेक वाक्यतया आदिरन्तेन सहेता इति सूत्रेण सह एक वाक्यतया सुवादि संज्ञा सूत्रत्वं, सुवादि इत्यत्र आदि शब्देन तिङ्ग्राह्यः, स्वौजस इत्यादि इत्यत्र आदि शब्देन तिप्तश्चि इति सूत्रं ग्राह्यम्। एवंच स्वौजस इति सूत्रस्य सुवादि संज्ञा विधायकत्वं स्वादि प्रत्यय विधायकत्वं च बोध्यम्। एवमेव तिप्तश्चि इति सूत्रस्यापि आदिरन्तेन सहेता इति सूत्रेण सह एकवाक्यतायाः सत्वात् तिङ् संज्ञा विधायकत्वं तिङ् प्रत्यय विधायकत्वं च वर्तते इति नागेश भट्टानाम् आशयः। अधुना विचार्यते यत् अ इ उण् इमानि 14 सूत्राणि वर्तन्ते। तत्र सूत्र चतुष्टये अर्थात अ इ उण् ऋल् ऋक् ए ओङ् ऐ औच् इति सूत्र चतुष्टये तत्तत् सूत्रैः संधि कार्यं प्राप्तं। तत् संधि कार्यं कुतो न भवति? यथा अ इ उण् इति सूत्रे अ इ अत्र वर्तते, तर्हि आद् गुणः इति सूत्रेण अत्र गुणः प्राप्तः। गुणे कृते एचो यवा यावः इति सूत्रेण
अयादेशः प्राप्तः तर्हि अयादेशः गुणः एते सर्वेपि संहिताधिकार पठिताः अतः अत्र गुणः अयादेशादयश्च किमर्थं न जायन्ते इति प्रश्नः। तस्य प्रश्नस्य समाधानं ग्रन्थकृद्भिः उच्यते। येषु संहितायाः अविवक्षया न संधिकार्यम्। अत्र अ इ उण इत्यादौ संहितायाः विवक्षा न वर्तते, संहिता कर्तुम् इच्छा नास्ति, अतएव अत्र संधिकार्यं न जायते। तर्हि प्रश्नः यत् कुत्र संहिता विवक्षिता भवति, कुत्र संहिता विवक्षिता न भवति, तदर्थम् अभियुक्तैः उक्तं वर्तते। संहितैकपदे नित्या नित्या धातुपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते। एक पदे संहिता अर्थात संधिकार्यं नित्यं भवति। यथा रामेण अत्र राम शब्दात् टा प्रत्यये तस्य स्थाने इनादेशे राम इन इति जाते अत्र आद्गुणः इति सूत्रेण गुणः नित्यतया भवति, यतो हि इदम् एकं पदं वर्तते। तर्हि एकस्मिन् पदे संहिता नित्या भवति। नूतनाः छात्राः अवगच्छन्तु, संहिता इत्युक्ते संधिकार्यं। तर्हि एकपदे संधिकार्यं नित्यं भवति। संहितैकपदे नित्या नित्या धातुपसर्गयोः धातुपसर्गयोर्मध्ये प्राप्तं संधिकार्यं नित्यं भवति। यथा अधीते इं अध्ययने अयं धातुः सर्वदा अधिपूर्व एव भवति। तर्हि अत्र अधीते इत्यादौ संधिकार्यं नित्यं भवति। तर्हि संहितैकपदे नित्या नित्या धातुपसर्गयोः नित्या समासे समासेपि संहिताकार्यं नित्यं भवति। यथा विद्यायाः आलयः इति लौकिक विग्रहे विद्याङस् आलयसु इत्यलौकिक विग्रहे षष्ठी इति सूत्रेण समासे कृते समासत्वात् प्रातिपदिक संज्ञायां सुपो धातु प्रातिपदिकयोः इति सूत्रेण विभक्तेः लुक् कृते विद्या आलय इति स्थिते। अत्र आद्गुणः इति सूत्रेण गुणः प्राप्तः, तं प्रबाध्य अकः सवर्णे दीर्घः इति सूत्रेण सवर्ण दीर्घः प्राप्तः, तं प्रबाध्य अत्र ओमाङोश्च इति सूत्रेण पररूपं भवति। तर्हि अत्र विद्यालय शब्दे समासः अस्ति। समासे संहिता नित्या भवति, संधिकार्यं नित्यतया प्रवर्तते। तर्हि विद्यालय शब्दे सर्वदा ओमाङोश्च इति सूत्रेण पररूपमेव प्रवर्तते। कदाचिदपि विद्या आलयः इति संधिकार्यं अकृत्वा प्रयोगः क्रियते चेत् सप्रयोगः असाधुरेव स्यात्। तर्हि समासे संहिता कार्यं नित्यं भवति, किन्तु वाक्ये
संहिता कार्यं विवक्षितं भवति। विवक्षितम् इत्युक्ते यदा कर्तुम् इच्छा वर्तते, संधि कार्यं कर्तुम् इच्छा वर्तते तदानीं कर्तुं शक्यते। इच्छा नास्ति तर्हि संधि कार्यं न क्रियते तदापि वाक्यस्य असाधुत्वं न भवति। यथा पश्यन्तु, रामेण आगतः विद्यालयः। अत्र रामेण आगत, अत्र ओमांगोश्च इति सूत्रेण पररूपं प्राप्तमस्ति। तर्हि रामेणागतो विद्यालयः इति संधि कार्यं कृत्वापि वाक्यं प्रयोक्तुं शक्यते। रामेण आगतो विद्यालयः, यदा ओमांगोश्च इति सूत्रेण पररूपं न क्रियते तदापि अधः वाक्यं प्रयोक्तुं शक्यते। उभयथापि वाक्यस्य साधुत्वं भवति। तर्हि समासे वाक्ये संहिता विवक्षिता भवति। वक्तुः इच्छायाः उपरि संधि कार्यम् आधारितं भवति। यदा वक्ता इच्छेत् तदा संधि कार्यं कर्तुं शक्नुयात्। यदि वक्ता नेच्छति तदा संधि कार्यं न क्रियते तदापि वाक्यस्य असाधुत्वं नास्ति। तर्हि वाक्ये संहिता अविवक्षिता भवति। अविवक्षिता संहिता सत्यपि वाक्यस्य असाधुत्वं न भवति। अविवक्षिता इत्युक्ते यदा इच्छा नास्ति संधि कार्य संपादनस्य तदानीमपि वाक्यस्य असाधुत्वं न भवति। तर्हि वाक्ये संहिता वक्तुः इच्छाधीना वर्तते, विवक्षिता भवति। तर्हि अत्रापि अ इ उण इत्यादावपि संहितायाः अविवक्षा वर्तते। अतः संहितायाः अविवक्षितत्वात् संधि कार्यम् अत्र न जातम्। संहिता वाक्ये अविवक्षिता अस्ति तर्हि वाक्यम् इत्युक्ते एक तिङ् वाक्यम्। एकं बहुधा समर्थः पदविधि इति सूत्रे बहुधा वाक्यस्य लक्षणं कृतं वर्तते। आख्यातं साव्यय कारक विशेषणं वाक्यम् इदमपि वाक्य लक्षणम् अस्ति। एवंच एक तिङ् वाक्यम् इदमपि वाक्य लक्षणं वर्तते। वार्तिक कृतिभिः एक तिङ् वाक्यम् इत्यत्र एकं तिङन्तं प्रधानं यस्मिन् तत् एक तिङ् वाक्यम् इति लक्षणं स्वीकृतम्। तर्हि अत्र तिङन्तं पदं न श्रूयते तर्हि अस्य वाक्यत्वं कथम् अस्माभिः अवगन्तुं शक्यते? अ इ उण् इति सूत्रे क्रियाबोधकं तिङन्त पदं श्रूयते। राहुल जी, न श्रूयते न श्रूयते न श्रूयते। अत्र वाक्यत्वम् अस्त्येव न। तर्हि अत्र संहितायाः कथम् अविवक्षितत्वं वक्तुं शक्यते? यदि वाक्यम् अधः वाक्यं स्यात् तदा संहिता अत्र अविवक्षिता अस्ति इति वक्तुं शक्यते। किन्तु अत्र एक तिङ् वाक्यम् इति वाक्यस्य यल्लक्षणमस्ति तल्लक्षणलक्षितत्वाभावात् अ इ उण इत्यादीनां वाक्यत्वाभावेन
अत्र संहितायाः अविवक्षा वक्तुं न शक्यते। रामेण आगतो विद्यालयः इत्यादौ अस्तु संहितायाः अविवक्षा, यतोहि तत्र रामेण आगतो विद्यालयः इत्यत्र वर्तते सर्वमपि वाक्यं क्रियायां परिसमाप्यते इति नियमेन तत्र अस्ति वर्तते इत्यादि पदानाम् अध्याहारः कर्तुं शक्यते। तेन तस्य वाक्यत्वं सम्पादयितुं शक्यते। किन्तु अत्र अ इ उण इत्यादि सूत्रचतुष्टये क्रियायाः प्रतीत्यभावात् क्रियाबोधकं पदमपि अध्याहृत्य तस्य वाक्यत्वं सम्पादयितुं न शक्यते। वाक्यत्वं नास्ति तर्हि कथं अधुना तस्य कथं संहितायाः अविवक्षा अस्ति इति नागेशभट्टैः उच्यते। तर्हि अस्य प्रश्नस्य समाधानं यत् भगवता भाष्यकृता अ इ उण इत्यादि सूत्र व्याख्यानावसरे अत्वावच्छिन्नं साधु इत्वावच्छिन्नं साधु इति उक्तं वर्तते। सर्वस्यापि सूत्रस्य साधुत्व बोधन पर्यन्तं व्यापारः। इको यणचि इति सूत्रस्यापि इकस्थाने यण भवति संहितायां विषये अचिपरतः स च साधु एतावत् पर्यन्तं व्यापारः वर्तते। केवलम् इकस्थाने यण भवति अचिपरतः संहितायां विषये अयम् अर्थः न, अपितु साधुत्व बोधन पर्यन्तं सर्वेषामपि विधिशास्त्राणां व्यापारः। कथं साधुत्व बोधन पर्यन्तं कथं व्यापारः? तर्हि व्याकरणस्य एकम् इदमपि प्रयोजनं वर्तते, साधुत्वबोधनं। साधुत्वबोधनमपि व्याकरणस्य प्रयोजनं। पश्यन्तु, अत्र ये विद्वांसः सन्ति तेषां कृते विशिष्यतया उच्यते, कदाचित् तेषाम् उपयोगाय स्यात्। व्याकरणाध्ययनस्य चत्वारि प्रयोजनानि वर्तन्ते। परम प्रयोजनं, परम प्रयोजनं, प्रयोजनं गौण प्रयोजनं। व्याकरणाध्ययनस्य, पुनः वदामि, व्याकरणाध्ययनस्य चत्वारि प्रयोजनानि वर्तन्ते। परम प्रयोजनं, परम प्रयोजनं, प्रयोजनं गौण प्रयोजनं। तत्र महाभाष्ये पस्पशायां प्रयोजनं गौण प्रयोजनं च भाष्यकृता कंठरवेणैव निगदितम्। रक्षोहागम लघ्व संदेहाः प्रयोजनम्। तर्हि रक्षा, ऊहः, आगमः, लघु, असंदेहः व्याकरणाध्ययनस्य पंच प्रयोजनानि वर्तन्ते। तदग्रे पुनः गौण प्रयोजनानि अपि भाष्यकृद्भिः दुष्टः शब्दः ते सुरा इत्यादिभिः गौण प्रयोजनानि अपि प्रतिपादितानि सन्ति। तर्हि भाष्ये व्याकरणस्य प्रयोजनं भाष्यकृता प्रतिपादितं, गौण प्रयोजनं प्रतिपादितम्।
भर्तृहरिणा साधुत्व ज्ञान विषया सैषा व्याकरण स्मृतिः इत्युक्तम्। एषा व्याकरण स्मृतिः साधुत्व ज्ञान विषया। तर्हि साधुत्व ज्ञानं व्याकरणाध्ययनस्य परम प्रयोजनम्। परम प्रयोजनस्य प्रयोजनं वर्तते रक्षोहागम लघ्व संदेहाः। अतएव टीका महाभाष्य टीकायां प्रयोजन प्रयोजनं प्रतिपादयति भाष्यकारः। तर्हि व्याकरणाध्ययनस्य परम प्रयोजनं वर्तते शब्दानां साधुत्व ज्ञानम्। शब्दानां साधुत्व ज्ञानं किमर्थं कर्तव्यं? तर्हि वेदानां रक्षार्थम्। लोपागम वर्ण विकारज्ञो हि सम्यग् वेदान् परिपालयिष्यति, तस्मात् अध्येयं व्याकरणम्। अधुना तर्हि त्रीणि प्रयोजनानि लब्धानि। परम प्रयोजनं वर्तते मोक्षः। परम प्रयोजनं मोक्षः अस्ति इत्यत्र बहूनि आचार्याणां वचन रूपाणि प्रमाणानि उपलभ्यन्ते। वाक्यपदीयेव इयं सा मोक्षमाणानाम् अजिह्वा राजपद्यति इति उक्तम्। मोक्षं कामयमानानाम् इयं व्याकरण स्मृतिः अजिह्वा राजपद्धतिः अवक्रा राजपद्धतिः वर्तते। राजपद्धति इत्युक्ते नेशनल हाईवे, तत्र गन्त्री प्रचलति, तर्हि तस्याः गन्त्र्याः महान् वेगः भवति। पुनः राजपद्धतिः, पद्धति इत्युक्ते मार्गः, राजमार्गः अवक्रः भवति, अकुटिलः भवति, तत्र वक्रता न भवति। तर्हि अत्र व्याकरण स्मृति रूपा या राजपद्धतिः वर्तते, यः राजमार्गः वर्तते, तेन मार्गेण मोक्षः प्राप्तुं शक्यते। तर्हि मोक्षः व्याकरणाध्ययनस्य परम प्रयोजनम्। भगवती श्रुतिरपि वदति एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुक् भवति। शिक्षायामपि वर्णोच्चारण प्रयोजन निरूपणावसरे व्याघ्री यथा हरेत् पुत्रान् द्रंष्ट्राभ्यां न च ताडयेत् भीता पतनशीलाभ्यां तद्वद् वर्णान् प्रयोजयेत् एवं वर्णाः प्रयोक्तव्याः नाव्यक्ता न च पीडिताः सम्यक् वर्ण प्रयोगेन ब्रह्मलोके महीयते इत्युक्तम्। सम्यक् वर्ण प्रयोगेन ब्रह्मलोके महीयते। वर्ण इति वर्ण घटित पदस्य वर्ण घटित वाक्यस्य च उपलक्षणम्। तर्हि सम्यक् वर्ण प्रयोगेन, सम्यक् पद प्रयोगेन, सम्यक् वाक्य प्रयोगेन ब्रह्मलोके महीयते। एतेन व्याकरणाध्ययनस्य परम प्रयोजनं मोक्षः इति अस्माभिः अवगन्तुं शक्यते।
तर्हि संपूर्ण व्याकरण शास्त्रालोचनेन व्याकरणाध्ययनस्य चत्वारि प्रयोजनानि लब्धानि वर्तन्ते। परम प्रयोजनं, प्रयोजनं, गौण प्रयोजनं। तेषु प्रयोजनेषु द्वितीयं प्रयोजनं वर्तते साधुत्व ज्ञानं, परम प्रयोजनं। तर्हि अधुना सर्वेषामपि विधिशास्त्राणां साधुत्वबोधन पर्यन्तं व्यापारः अंगीकार्यः इति अग्रे नागेशभट्टैः इको यणचि इत्यादौ स्वयमेव वक्ष्यते। तर्हि अधुना अ इ उण इत्यादि शास्त्रैरपि अत्वावच्छिन्नं साधु इत्वावच्छिन्नं साधु इति तत्तद्वर्णानां साधुत्वं बोधितव्यम्। तर्हि अत्वावच्छिन्नं साधु इत्युक्ते अत्र सर्वं वाक्यं क्रियायां परिसमाप्यते इति नियमात् क्रियाबोधकं किंचित पदम आवश्यमेव अपेक्षते। क्रियाबोधकं पदम अपेक्षते चेत् तस्याः क्रियायाः वाक्ये प्रतीत्यर्थं क्रियाबोधकं पदम आवश्यम अध्याहर्तव्यम्। तर्हि अत्रापि अध्याह्रियते। सा अत्वावच्छिन्नं साधु भवति, इत्वावच्छिन्नं साधु भवति, उत्वावच्छिन्नं साधु भवति। तर्हि भवति भवति इति सर्वत्र अनुसज्यते। तर्हि अधुना एकतिङ् वाक्यम् इति लक्षणलक्षितं वाक्यत्वम् अत्र संघटते न वा? संघटते एव। अत्वावच्छिन्नं साधु इत्वावच्छिन्नं साधु इत्युक्ते वाक्येन निराकाङ्क्षार्थबोधः न जायते। यदा अत्वावच्छिन्नं साधु भवति, इत्वावच्छिन्नं साधु भवति इति क्रियाबोधकं पदं प्रयुज्यते, तदा एव निराकाङ्क्षार्थबोधः जायते। अतः अत्र भवति अथवा विद्यते अथवा अस्ति इत्यादि क्रियाबोधकं पदम् अध्याहृत्य अस्य वाक्यत्वं सम्पादनीयम्। एवञ्च अत्र वाक्यत्वस्य सत्त्वात् संहितायाः अविवक्षा वक्तुं शक्यते इति धियैव नागेशभट्टैः येषु संहितायाः अविवक्षितत्वात् न सन्धिकार्यम्। अथवा अत्र संधि विषये भगवता भाष्यकृतापि संदेहः न उपस्थापितः, न वा संध्याभावे अस्य असाधुत्वं प्रतिपादितम्। तस्मात् यथा वाक्यलक्षणं परिष्कर्तव्यं, वाक्यलक्षणस्य तथा परिष्कारः अस्माभिः करणीयः। यल्लक्षणम् अ इ उण इत्यत्रापि गच्छेत् इति भवन्तः चिन्तयन्तु। कीदृशं वाक्यलक्षणं कर्तव्यं? यत् वाक्यलक्षणं रामः गच्छति इत्यत्रापि गच्छेत्, पश्य मृगो धावति इत्यत्रापि गच्छेत्, एवञ्च अ इ उण इत्यत्रापि गच्छेत्। भवतां गृहकार्यं वर्तते, विचिन्त्य श्वः ज्येष्ठाः वदन्तु। तर्हि अत्र वाक्यत्वम् अस्ति, अतः संहितायाः अविवक्षितत्वात् न सन्धिकार्यम्। तदुक्तं नागेशभट्टैः येषु संहितायाः अविवक्षया न सन्धिकार्यम्। पुनः अत्र विभक्त्युत्पत्तिः कथं न भवति इति प्रश्नः। अ इ उण इत्यादौ
प्रत्येकं वर्णेभ्यः विभक्त्युत्पत्तिः कथं न भवति इति प्रश्नः। तस्य प्रश्नस्य समाधानाय शेखरे उक्तम् अनुकरणत्वेन सौत्रत्वाच्च वर्णेभ्यो न विभक्त्युत्पत्तिः। अस्य शेखर ग्रन्थस्य अयमाशयः अनुकरणत्वेन सौत्रत्वाच्च। अत्र यः चकारः वर्तते स हेत्वर्थकः। चकारः हेत्वर्थकः अस्ति। अतः अत्र यतः सौत्रत्वम् अतः अनुकरणत्वम् तस्मात् प्रत्येकं वर्णेभ्यः न विभक्त्युत्पत्तिः इति वाक्ययोजना। अनुकरणत्वेन सौत्रत्वाच्च वर्णेभ्यः न विभक्त्युत्पत्तिः। पूर्वम् अस्याः पंक्तेः योजना कार्या। तर्हि सौत्रत्वाच्च इत्यत्र चकारः न समुच्चयार्थकः अपितु हेत्वर्थकः। यथा लोपश्च बलवत्तरः। लोपश्च इत्यत्र चकारः हेतु द्योतकः। तदवत् अत्रापि चकारः हेत्वर्थकः वर्तते। तर्हि अधुना वाक्ययोजना कीदृशी जायते? यतः सौत्रत्वम् अतः अनुकरणत्वम् तस्मात् अर्थात् अनुकरणत्वात् वर्णेभ्यः अकारादिभ्यः न विभक्त्युत्पत्तिः इति वाक्ययोजना। अधुना अस्याः पंक्तेः तर्हि अस्ति चेत् सूत्रत्वम् अस्त्येव। तर्हि यतः सौत्रत्वम् अतः अनुकरणत्वम्। अनुकरणत्वात् प्रत्येकं वर्णेभ्यः न विभक्त्युत्पत्तिः। अस्याः पंक्तेः अयम् अभिप्रायः यत् अ इ उण इत्यादौ प्रत्येकं वर्णाः अनुकरणभूताः वर्तन्ते। कस्य अनुकरणं? तर्हि अथर्वणे अ इ उ रिल् रि ए औ एतादृशी आनुपूर्वी पठिता वर्तते। वेदे एतादृशी आनुपूर्वी पठिता वर्तते। तस्याः आनुपूर्व्याः इदम् अनुकरणं वर्तते। तर्हि यस्य अनुकरणं भवति तत् अनुकार्यम् इति कथ्यते। तर्हि अनुकार्यं वर्तते वेदे पठिता आनुपूर्वी। अनुकरणमस्ति अ इ उण इत्यादौ प्रत्येकं वर्णः। तर्हि अनुकार्य अनुकरण स्थले द्वौ पक्षौ स्तः। अभेद पक्षः भेद पक्षश्च। अनुकार्य अनुकरण स्थले भेदाभेद पक्षौ स्तः इत्यत्र प्रमाणं वर्तते भगवतः पाणिनेः निर्देश एव। यथा भुवो भुक् लुङ् लिटोः क्षीयो दीर्घात् इत्यादि सूत्रेषु भुवः इति निर्देशः वर्तते, क्षीयः इति निर्देशः वर्तते। अत्र भुवो भुक् लुङ् लिटोः भूधातोः लुक् लुङ् लिट् संबंधी अचिपरतः बुगागमः भवति इति सूत्रस्य अर्थः। अधुना भुवः इति षष्ठ्यन्तं पदं वर्तते। भू इत्यस्मात् षष्ठी विभक्ति। षष्ठी विभक्ति प्रातिपदिकादेव भवति। तर्हि अत्र प्रातिपदिक संज्ञा भवितुं नार्हति।
यतो हि प्रातिपदिक संज्ञा विधायकं सूत्रं वर्तते अर्थवद धातुर प्रत्ययः प्रातिपदिकम्। अस्मिन् सूत्रे अधातुरिति पर्युदाशः कृतः वर्तते, तेन धातु भिन्नस्यैव प्रातिपदिक संज्ञा भवति। तर्हि इदानीम् अयं भू धातुरेव वर्तते, तर्हि यस्य प्रातिपदिक संज्ञा एव न स्यात्। प्रातिपदिकत्वाभावे प्रातिपदिकाधिकारे पठितः सुप्रत्ययः अपि भू इत्यस्मात् न स्यात्, यतो हि स्वादयः प्रातिपदिकम् उद्दिश्यैव जायन्ते। भू इत्यस्य प्रातिपदिकत्वाभावात् ततः षष्ठी विभक्ति एव न स्यात्। एवञ्च भुवः इति निर्देशानुपपत्तिः। अतः षष्ठी विभक्ति विधानाय इदं वक्तव्यं भू इति अनुकरणं वर्तते। कस्य अनुकरणं? भूसत्तायाम् इति धातु पाठे पठितस्य भू इत्यस्य अनुकरणं। तर्हि अनुकरणे द्वौ पक्षौ स्तः, भेद विवक्षा पक्षः अभेद विवक्षा पक्षश्च। तर्हि अत्र भेद विवक्षा पक्षः अंगीक्रियते। भेद विवक्षा पक्षः यदा अंगीक्रियते तर्हि अनुकार्यात् अनुकरणं भिन्नं भवति। अनुकार्यात् अनुकरणं भिन्नं भवति। तर्हि तत्र भू यः धातुः वर्तते तस्मात् अयं सूत्रपठितः भू शब्दः भिन्नः अस्ति। तस्याः आनुपूर्व्याः एव बोधकः, किन्तु अयं भिन्नः। अतः अत्र धातुत्वं नास्ति, तेन अधातु इति पर्युदासः अत्र न प्रवर्तते। अतः प्रातिपदिक संज्ञा जाता। प्रातिपदिक संज्ञा जाता चेत् षष्ठी विभक्ति आगता भू शब्दात्। अधुना भुवः इत्यत्र अचिस्नु धातु भ्रुवां यवोः यङ्गु अङ्गौ इति सूत्रेण वङादेशः कृतः वर्तते। तर्हि वङादेशः धात्वयव ऊकारस्य स्थाने एव वङादेशः भवति। यदि अत्र धातुत्वं नास्ति चेत् वङादेशः न स्यात्। अतः अभेद विवक्षा पक्षोपि अंगीकार्यः अत्रैव। तर्हि अभेद विवक्षांगी पक्षांगीक्रियते, तर्हि धातु अभिन्नत्वम् अत्र भू शब्दे अस्ति। अतः धातुत्वम् आगतं, तस्मात् तदवयवस्य ऊकारस्य स्थाने वङादेशः भवति, तेन भुवः इति निर्देशः भवति। तर्हि स्वादि विभक्ति उत्पत्त्यर्थम् अर्थात षष्ठी विभक्ति उत्पत्त्यर्थम् अत्र भेद विवक्षा पक्षांगीकार्यः, वङादेश सिद्ध्यर्थम् अभेद विवक्षा पक्षः अंगीकार्यः। तर्हि भेदाभेदयोः अनुकरण स्थले भेदाभेदौ द्वौ पक्षौ भवतः इत्यत्र भगवतः पाणिनेः निर्देश एव प्रमाणं वर्तते। भुवो भुग्लुङ् लिटोः एवमेव क्षीयो दीर्घात् क्षीयः इत्यत्रापि। अत्र क्षीयः इति पंचम्यन्तं पदम्। अतः क्षी इत्यस्मात् पंचमी विभक्त्युत्पत्त्यर्थम् भेद विवक्षा पक्षः अत्र यङादेश सिद्ध्यर्थम् अभेद विवक्षा पक्षः अंगीकार्यः। तर्हि अत्र क्षीयो दीर्घात् इति सूत्रघटक क्षीयः इति निर्देशः अपि प्रमाणं वर्तते। भेदाभेद विवक्षा भेदाभेद पक्ष स्वीकारे अनुकार्य अनुकरण स्थले भेदाभेद पक्ष स्वीकारे भगवतः पाणिनेः तत्तद् निर्देशः प्रमाणं वर्तते। तर्हि अत्र अभेद विवक्षा पक्षः अंगीक्रियते। तर्हि अनुकरणत्वेन इत्यस्य अर्थः अभेदानुकरणत्वेन। अनुकरणत्वेन इत्यस्य अर्थः अभेदानुकरणत्वेन। तथा च अधुना वाक्ययोजना कीदृशी?
यतः सौत्रत्वम् अतः अभेदानुकरणत्वम् तस्मात् अभेदानुकरणात् वर्णेभ्यः न विभक्त्युत्पत्तिः। अधुना अभेदानुकरण पक्षे प्रत्येकं वर्णेभ्यः विभक्त्युत्पत्तिः न भवति, तत्र कः हेतुः? तर्हि उच्यते अभेदानुकरण पक्षे अनुकरणम् अनुकार्यं बोधयति, किन्तु तदानीम् अनुकार्य निरूपिता शक्ति अनुकरणे न भवति। अभेद विवक्षा पक्ष अभेद इत्यस्य अर्थः सादृश्यम्। अभेद विवक्षा पक्षे अनुकार्ये या आनुपूर्वी वर्तते सा एव तादृशानुपूर्वी सदृशानुपूर्वी अनुकरणेऽपि अस्ति। पश्यन्तु, अनुकार्यं वर्तते वेदे पठितः अकारः, अनुकार्यस्य अनुपूर्वी अत्वरूपानुपूर्वी, तत्सदृशानुपूर्वी अनुकरणस्य अ इ उण इति सूत्रे पठितस्य अकारस्य अस्ति न वा? न श्रूयते? आमां श्रूयते। अस्ति न वा? अतः अधुना अभेद इत्युक्ते सादृश्यं, तर्हि सादृश्य ज्ञानादेव अभेद विवक्षा पक्षे अनुकरणम् अनुकार्यं बोधयति। अत्र वृत्ति न वर्तते, अनुकार्य निरूपिता वृत्ति अनुकरणे नास्ति, सादृश्य ज्ञानेनैव अनुकरणम् अनुकार्यं बोधयति। तर्हि एतेन किमागतं? तर्हि उच्यते यदा सादृश्य ज्ञानेन अनुकरणम् अनुकार्यं बोधयति तदा अनुकरणे अर्थवत्वमेव नास्ति। अर्थवत्वं नाम वृत्त्या अर्थ विषयक बोधजनकत्वम् अनुकरण अर्थवत्वम्। वृत्ति इत्युक्ते शक्ति लक्षणा व्यंजना, तर्हि वृत्त्या अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। तर्हि अभेद विवक्षा पक्षे अनुकरणं सादृश्य ज्ञानेनैव अनुकार्यं बोधयति। तर्हि अनुकार्य निरूपिता शक्ति अनुकरणे न वर्तते। लक्षणावृत्ति वा अनुकरणे नास्ति, व्यंजनावृत्ति वा अनुकरणे नास्ति, अपितु सादृश्य ज्ञानेनैव अनुकरणम् अनुकार्यं बोधयति। तर्हि सादृश्य ज्ञानेन अर्थ विषयक बोधजनकत्वम् अनुकरणे वर्तते, वृत्त्या अर्थ विषयक बोधजनकत्वम् अभेद विवक्षा पक्षे अनुकरणे नास्ति। अतः अर्थवत्वाभावादेव अभेद विवक्षा पक्षे अनुकरणस्य प्रातिपदिक संज्ञा न भवति। प्रातिपदिकत्वाभावाच्च प्रत्येकं वर्णेभ्यः विभक्त्युत्पत्तिः न जायते इति। अधुना भवतां प्रश्नः स्यात्, अस्तु अभेद विवक्षा पक्षे वृत्त्या अर्थ विषयक बोधजनकत्वाभावात् अनुकरणस्य अर्थवत्वाभावेन प्रातिपदिक संज्ञायाः अभावात् अनुकरणभूतेभ्यः प्रत्येकम् अकारादिभ्यः विभक्त्युत्पत्तिः नास्ति इति तु वक्तुं शक्यते सम्यक्, किन्तु यदा भेद विवक्षा पक्षम् अंगीकुर्मः तदानीं तु अनुकार्य निरूपिता शक्तिः अनुकरणे तिष्ठति। तदानीं सादृश्य ज्ञानेन अनुकरणम् अनुकार्यं न बोधयति, अपितु वृत्त्या एव अनुकार्यं बोधयति अनुकरणम्। तर्हि
भेद विवक्षा पक्षे वृत्त्या अर्थ विषयक बोधजनकत्व रूप अर्थवत्वस्य सत्वात् प्रातिपदिक संज्ञा स्यति। एवञ्च भेद विवक्षा पक्षे प्रत्येकं वर्णेभ्यः अकारादिभ्यः विभक्त्युत्पत्तिः तदवस्था तस्य द्विविधं समाधानम् उच्यते। तर्हि अस्मिन् भेद विवक्षा पक्षे सौत्रत्वात् न विभक्त्युत्पत्तिः इति वक्तव्यम्। सौत्रत्वात् न विभक्त्युत्पत्तिः भेद विवक्षा पक्षे एकं समाधानं। द्वितीयं समाधानं वर्तते यत् इमे अकारादयः वर्णाः चादिगणे पठिताः। चादिगण पठितत्वात् अस्य निपात संज्ञा एवञ्च निपात संज्ञायां सत्यां स्वरादि निपातमव्ययम् इति सूत्रेण अव्यय संज्ञा भवति। अतः अव्यय संज्ञकेभ्यः उत्पन्नायाः विभक्तेः अव्ययादाप्सुपः इति सूत्रेण लुक् भविष्यति। अतः अत्र विभक्तेः श्रवणं नास्ति। किन्तु द्वितीयं समाधानं यत् टीकाकृद्भिः प्रदत्तं तत्र किञ्चित् आलोचनीयम्। यतोहि अकारादयः वर्णाः चादिगणे पठिताः, अ इ उ रि लृ एते वर्णाः। अतः एतेषां वर्णानाम् अव्यय संज्ञा भविष्यति। अव्ययादाप्सुपः इति सूत्रेण अच बोधक वर्णेभ्यः विभक्तेः लुक् वक्तुं शक्यते। किन्तु यदा हकारादिभ्यः वर्णेभ्यः अभेद विवक्षा पक्षे भेद विवक्षा पक्षे विभक्त्युत्पत्ति स्यात् तदा ह इति पदं स्यात्। एवञ्च अत्र होढः हस्य ढस्यात् झलि पदान्ते इत्यर्थकेन होढः इति सूत्रेण ढत्वापत्तिः। एवमेव यमगणनम् अत्र नकारस्य भेद विवक्षा पक्षे प्रातिपदिकत्वम् अस्ति। तस्मात् विभक्त्युत्पत्तौ हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रेण सुसंबंधी अपृक्त हलः लोप्यपि न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्तिः। उच्चारण सामर्थ्यात् नकार लोपः न भवति इति उच्यमाने तु हयवरट् इत्यत्र होढ इति सूत्रेण ढत्वापत्तिः। घटधस् इत्यत्र घटधस् इत्यत्र तत्तत् सूत्र प्रवृत्तौ अनिष्ट रूप श्रवणापत्तिश्च दुर्वारा स्यात्। अतः अत्र भेद विवक्षा पक्षे अव्यय संज्ञकत्वात् अव्यय संज्ञकेभ्यः उत्पन्नायाः विभक्तेः लुक् भविष्यति इति समाधानं तु न मनोरमम्। आपाततः इदं समाधानं शंकावारकं न भवति। शंका दोषः तदवस्था एव तिष्ठति। अतः भेद विवक्षा पक्षे सौत्रत्वात् न विभक्त्युत्पत्तिः इति वक्तुं शक्यते। वस्तुतस्तु अत्र अभेद विवक्षा पक्ष एव इष्टः वर्तते। भेद विवक्षा पक्षः भाष्यकारस्य न इष्टः। यतोहि सर्वत्र अनुकरण स्थले भेदाभेद
उभयविधः पक्षः अंगीक्रियेत तथा सति सर्वनाम्नः स्मै ता नसि नसामिनात् स्याः नसिन्योः स्मात् स्मिनौ नसिन्योः नसिनि इमौ प्रत्ययौ स्तः। अधुना प्रत्यय भिन्नस्य प्रातिपदिक संज्ञा विधीयते तर्हि अभेद विवक्षा पक्षे प्रातिपदिकत्वाभावात् विभक्ति उत्पत्तिः इदं तु वक्तुं न शक्यते, अत्र विभक्तिः वर्तते। अतः सर्वत्र यदि द्वयोः पक्षयोः आवश्यकत्वेन स्वीकारः स्यात् तर्हि नसिन्योः इत्यत्र अभेद विवक्षा पक्षे विभक्तेः श्रवणानुपपत्ति रूपः दोषः अवारणीयः स्यात्, वारयितुं न शक्यते। अतः तत्र केवलं नसिन्योः स्मात् स्मिनौ इत्यत्र केवलं भेद विवक्षा पक्षः यथा अंगीकृतः तदवत् अ इ उण् इत्यादौ केवलम् अभेद विवक्षा पक्ष एव अंगीकर्तव्यः। यदा अभेद विवक्षा पक्ष अंगीक्रियते तदा पूर्वोक्तरीत्या प्रातिपदिकत्वाभावात् एव विभक्त्युत्पत्तिः न भविष्यति इति सर्वं मनसि निधाय नागेश भट्टैः अनुकरणत्वेन सौत्रत्वात् वर्णेभ्यो न विभक्त्युत्पत्तिः इत्युक्तम्। अग्रे अ इ उण् इत्यादौ प्रत्येकं वर्णेभ्यः कार प्रत्ययः कुतो न भवति इति प्रश्नः। तस्य अत्र किञ्चित् विस्तृतं व्याख्यानम् अपेक्षते। कालः जातः, अतः अयं पाठः श्वः वक्ष्यते। गुरुजी प्रणाम। गुरुजी हाँ हाँ वदन्तु। प्रणाम गुरुजी। भेदपक्षे तत्र समाधानद्वयम् उक्तम्। आदौ उक्तं सूत्रत्वात् न विभक्त्युत्पत्तिः इति। मम प्रश्नः सूत्रत्वात् न विभक्त्युत्पत्तिः इति केनचित् सूत्रे एवम् एकम् उदाहरणं कथयतु यत्र सूत्रत्वात् विभक्त्युत्पत्तिः न जाता। तादृशं किमपि सूत्रम् अस्ति वा? बहुलं छन्दसि छन्दोवत् सूत्राणि भवन्ति खलु। आमां छन्दोवत् सूत्राणि भवन्ति। तर्हि एकं सूत्रं वर्तते बहुलं छन्दसि। छन्दसि बहुलं कार्यं दृश्यते। बहुलं चतुर्विधं, क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः, क्वचित् विभाषा क्वचिदन्यदेव, विधेर्विधानं बहुधा समीक्ष्य चातुर्विधं बाहुलकं वदन्ति। तर्हि अत्र पश्यन्तु, क्वचित् अप्रवृत्तिः इति एकं बहुलं वर्तते। तर्हि अत्र भेद विवक्षा पक्षे स्वौजसिति सूत्रस्य प्रवृत्तिः आसीत्, किन्तु बाहुलकात् स्वौजसिति सूत्रमत्र न प्रवर्तते। एतत् सूत्रं बहुलं छन्दसि इत्यत्र आगच्छति। हाँ, अत्र बाहुलकं कथमत्र? बाहुलकम् इत्युक्ते बहुलं छन्दसि इति सूत्रे बहुलग्रहणं कृतं वर्तते खलु। हाँ, परन्तु अत्र तद् बहुलग्रहणं नास्ति। मम अयुं सूत्रे मम प्रश्नः अस्ति, भवता उक्तं यत् सूत्रत्वात् अयुं सूत्रे न विभक्त्युत्पत्तिः। हाँ, प्रश्नः पाणिनीयसूत्रे तथा किमपि सूत्रमस्ति वा यत्र विभक्त्युत्पत्तिः नास्ति? अस्ति अस्ति। भो भगो अघो अपूर्वस्य योसि। तत्र किमस्ति? भो भगो अघो अपूर्वस्य योसि। तत्र कस्मिन् पदे सूत्पत्तिः नास्ति? भो इत्यत्र वा? भो भगो अघो। आमां। तस्मात् सूत्रत्वात् सूत्पत्तिः न भवति इति दृश्यते। हाँ, दृश्यते। सौत्रत्वात् केवलं न सौत्रत्वात् सुप्रत्ययस्य उत्पत्ति एव न, अपितु सौत्रत्वात् तत्तत् कार्याणि सूत्रेषु न भवन्ति इत्यपि दृश्यते। हाँ, तत् दृश्यते। सौत्रत्वात् एकवचनं, सौत्रत्वात् द्विवचनम् इति नपुंसकत्वं तत् सर्वं दृश्यते। हाँ, आमां, स्पष्टं। नमांसि महोदय। हाँ,
एकः प्रश्नः अस्ति अभेदपक्षे हाँ तु सादृश्यज्ञानेन अर्थवत्त्वम् अस्ति हाँ अनुकरणस्य तर्हि हाँ सादृश्यज्ञानेन अर्थवत्त्वात् तत्र अर्थवत्त्वम् अस्तु न न अधुना अर्थवत् सूत्रे प्रविष्टम् अर्थवत्वं कीदृशम् वृत्त्या वृत्ति अर्थविषयकबोधजनकत्वम् अर्थवत्वम् अयमेव सिद्धान्तः वृत्त्या एव भवेत् हाँ हाँ वृत्त्या अर्थविषयकबोधजनकत्वम् एव अर्थवत्वम् अस्तु अस्तु तर्हि वृत्तिः त्रिविधा शक्तिलक्षणा व्यञ्जना एवञ्च शक्तिलक्षणा व्यञ्जना अन्यतर शक्तिलक्षणा व्यञ्जना अन्यतरेण अन्यतमेन अर्थविषयकबोधजनकत्वमेव अर्थवत्वम् सादृश्य ज्ञानं तु शक्तिः नास्ति लक्षणा न वर्तते व्यञ्जना नास्ति अतः सादृश्य ज्ञानस्य वृत्तित्वाभावात् तेन अर्थविषयकबोधजनकत्वेपि अर्थवत्वं न भवति अस्तु अस्तु महोदय तर्हि एकः अत्रैव प्रश्नः समापयामः अत्ववच्छिन्नं साधु इति किं नियमनं करोति वा साधुत्वं बोधयति अकारादिवर्णानां साधुत्वं बोधयति तत्पूर्वम् असाधुरासीत् वा तत्पूर्वतः एव वेदे दृश्यते यत् तत् साधु एव सत्यम् आसीत् अधुना सत्यम् अधुना साधु वर्तते असाधु अस्ति तत्र यदि शास्त्रेण साधुत्वं बोध्यते तदा अस्माभिः ज्ञातुं शक्यते यत् अयं प्रयोगः साधु अधुना पश्यन्तु शब्दः नित्यः यथा साधु शब्दः नित्यः तद्वत् अपभ्रंश शब्दोऽपि नित्यः तत्रापि प्रवाह नित्यता वर्तते अधुना भवन्तः ज्ञापयितुं शक्यते एदिके आछो इति वाक्यं कस्मात् कालात् प्रवृत्तं वर्तते ज्ञापयितुं शक्यते न तर्हि तत्रापि प्रवाह नित्यता अस्ति न वा तर्हि तस्य व्याकरणशास्त्रैः साधुत्वबोधनाभावात् साधुत्वं नास्ति अतएव तत्र शास्त्राणि न प्रवर्तन्ते अस्य कः अर्थः अत्ववच्छिन्नं अन्यथा साधु एखन आछो अत्ववच्छिन्नं साधु इत्यस्य कः अर्थः कः अयम् अकारः अकारः साधु वा साधु स च प्रयोक्तव्यः इकारः साधु स च प्रयोक्तव्यः यतोहि साधु शब्दानामेव प्रयोगः करणीयः साधुभिरेव भासितव्यम् न साधुभिः नापभाषितवैः न मलेच्छतवैः इति भाष्ये उक्तं खलु आमामां स्पष्टं तर्हि महोदय तत्र अस्तु भेदविवक्षपक्षः एकत्रैव अङ्गीकृतः नसिंहोः स्मात्मनि इत्यत्र अभेदपक्षः एकत्रैव अन्यत्र कुत्रापि न अभेदपक्षः अयं सूत्रे एव इति सिद्धान्तः वा सूत्रे अभेदपक्षः नसिंहोः इत्यत्र भेदपक्षः बुभो पुंलिङ् इत्यत्र भेदपक्षः अयमेव सिद्धान्तः सत्यम् एवम् अस्तु धन्यवादः एकेन पक्षेन यदि इष्टसिद्धिः भवति चेत् अपरेण पक्षेन दोषदानं न युज्यते एवं स्पष्टं अस्तु अत्र समापयामि मम अद्य महोदय मम एकः प्रश्नः अस्ति परिसरे महोदय श्वः विचारयिष्यामि अद्य मम परिसरे कार्यमस्ति मीटिंग वर्तते तदर्थं दूरवाणीं कुर्वन्ति आमामां महोदय नत्वा हमेशं नागेशस्तनुते अर्थप्रकाशकं मनोरमो मार्थतेहं लघुशब्देन्दुशेखरं श्रीगुरुभ्यो नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमामि।